ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిः శ్రీదసాదనం प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु. गणेशाय नमः. सरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरिः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः. स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु. ओम शांति शांति शांतिः. ओम नमो भगवते रुद्राय. ओम नमस्ते रुद्रमन्यवौतो दैशवे नमः. नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः. या तयुषुः शिवतमा शिवं बभूवते धनुः शिवाशरव्या या तपतया नो रुद्रमृडय. या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिचाकशी. यामिषुङ्गिरिशन्तहस्ते बिभर्चस्तवे शिवाङ्गिरिधृतां कुरुमाहि गुंसीः पुरुषं जगदे. शिवेण वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगुं सुमना असदे. अद्य वोचदधिभक्ता प्रथमो देव्योऽभिषगे अहीगुश्च सर्वा आञ्जम्भयन् सर्वा आश्चयातु धान्यः. असौ यस्ताम्रो वरुणौ तभभ्रुस्सु मङ्गलः. ये क्षेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रसो वै शागुं हेड ईमहे. असव्यो वसर्पथि नीलग्रीभो विलोहितः उदैनं गोपादृशन्नदृशन्नुदहार्यः. उदैनं विश्वाभूतानि च दृष्टो मृडयादिनः. नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे. अथो ये अस्य सत्त्वानोऽहं तेभ्यो कर्णमः. प्रमुञ्च धन्वरस्वभयोरात्नियोर्ज्याम् याश देहस्तैषवः पराता भगवोपप. अवतत्यधुनुस्त्वगुं सहस्राक्षसेषु दे निशीकल्याणा शिवो नः सुमना भव. जन्तनर्कवर्धिनो विशल्यो बाणवागुम् उत अरेशन्नस्येषवाभुरस्य निषङ्गतिः. याते हेतिर्मीनुष्टमहस्ते बभूव ते धनुः. यास्मान् विश्वदस्त्वमयक्ष्मया वरिभुजा. नमस्ते अस्त्वायुधायाणा ददाय धृष्णवे. उभाभ्यामुदते नमो बाहुभ्यां समदन्वने. हरिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः. असो युधस्तभारे अस्मन्निदेहितम्. शम्भवे नमः. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. ॐ हर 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 ॐ. नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय जोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः शस्याय च भैन्याय च नमः शिखत्याय च प्रभाक्षाय च. त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्. उर्वारुकवन्दनान् मृत्योर्मुक्षीयमामृतात्. ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्. उर्वारुकवन्दनान् मृत्योर्मुक्षीयमामृतात्.
ఓం త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాన్ మృత్యోర్ముక్షీయమామృతాత్ సంచ మే మయశ్చ మే భ్రియం చ మే ముఖామశ్చ మే కామశ్చ మే సౌమనసశ్చ మే భద్రం చ మే త్రయశ్చ మే వస్యశ్చ మే యశశ్చ మే భగశ్చ మే ద్రవిణం చ మే యంతా చ మే ధర్తా చ మే శ్రేమశ్చ మే దృష్ట మే విష్ణం చ మే మాత్రం సంవిక్ష మే యాత్రం చ మే సూశ్చ మే ప్రదూశ్చ మే శ్రేరం చ మే లయశ్చ మరుతం చ మే అమృతం చ మే యక్ష్మం చ మే నామయశ్చ మే జీవాతృశ్చ మే దీర్ఘాయధ్వం చ మే నమిత్రం చ మే భయం చ మే సుఖం చ మే శయనం చ మే శోషా చ మే సుజనం చ మే सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्यत्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषत्वद्विश्वोपदीपति अधिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महात्मेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः यस्य किञ्चिज्जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिस्तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कवितं समुद्रान्तं विश्वशम्भुवं पद्मघोषप्रदेशाशकं हृदयं चाप्यदामहम् अधोनिश्चापितश्चान्तेनाभ्यामुपरि तिष्ठते कालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततं शलालस्थलं प्रत्याघोषसन्निभम् अस्यान्ते सुसुरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्जर्विश्वतोमुखः सोऽग्रभग्वपदं यश्चन्नाहारमजरकविः दर्यगोर्धमतस्यायैरश्मयस्तस्य सन्तता सन्धामयतु स्वं देहमापादतलमस्तकः तस्य मध्ये मन्यसिकान्योर्धाघस्थितः एलतोयतमध्यस्था विद्युल्लेखे भवास्वरः एवारूपमत्तन्ये वेदाभास्वत्तणूपमा अस्याः शिखाया मध्ये परमात्मावस्थितः तब्रह्म स शिव स हरिसेन्द्र स्वोक्तः परमस्मरान् सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् अहनाववतु अहनो भुनक्तु अवीर्यं करवावहै एकस्मिन्नावलीनमस्तु मा विद्विषावहै ओम शांति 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 श्री गुरुभ्यो नमः हरि ओम गणेश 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 नमः ओम नमामि गणपति
సాయినాథ గురు గోవింద శ్రీ సాయినాథ గురు గోవింద పతిపురీశ్వర గోవింద ప్రశాంతి నిలయారాధే గోవింద మంగళమయ వరదే భవానీ మంగళమయ వరదే భవానీ మంగళమయ వరదే భవానీ మంగళమయ వరదే భవానీ మాతమహేశ్వరి దుర్గభవానీ మాతమహేశ్వరి దుర్గభవానీ మంగళమయ వరదే భవానీ गोपाल जय जय साई राम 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 हमारे साई राम हमारे साई राम
శంకర సదాశివ చంద్రశేఖర भक्तिपुरी में जन्म लिया जो साई बाबा नाम है। भक्तिपुरी में जन्म लिया जो साई बाबा नाम है। भक्तिपुरी में जन्म लिया जो साई बाबा नाम है। भक्तिपुरी में जन्म लिया जो साई बाबा नाम है। सब कुछ धर्म मुरली मनोहर साई बाबा नाम है। सब कुछ धर्म मुरली मनोहर साई बाबा नाम है। जन्म लिया जो साई बाबा नाम है। गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल। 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 कुंद माधव मुरली धारी नारायण गोपाल। कुंद माधव मुरली धारी नारायण गोपाल। नारायण गोपाल श्री हरि नारायण गोपाल। नारायण गोपाल श्री हरि नारायण गोपाल। नारायण गोपाल
गोविंद हरे गोपाल हरे हे गोपी गोपबाला गोविंद हरे गोपाल हरे हे गोपी गोपबाला गोविंद हरे
समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।